స్టార్ట్. నా పేరు హాస్యప్రియ. మా నాన్న పేరు కళ్యాణ్ రామ్. మా అమ్మ పేరు కృష్ణవల్లి. నేను థర్డ్ క్లాస్ చదువుతున్నాను. నేను థర్డ్ చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అద తృతీయోధ్యాయ కర్మయోగ. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निश्च पुरा प्रोक्ता मया नख ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति गच्छति नैकश्चिच्छनमपि जातु तिष्ठत्य कर्मकृत कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्मिन्द्रियाणि यस्मिन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणाः शरीरयात्रा पिछते न प्रसिद्ध्येत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यत्वम् एष वोऽस्पृष्टकामधुक् देवाद्भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगानि हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायेभ्यः यो भुक्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वकं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञैः प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अघायुरिन्द्रियारामः मोघं पार्थ स जीवति यस्त्वात्मरपि वे यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव कस्य नैव दुष्कृतमे कृतेनार्थः नै- नैव तस्य नैव कृतेनार्थः तस्य कृतेनाद्धः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कच्चिदद्रव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आसिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं मत्त एव च कर्मणि यदि ह्यहं न वर्तया जातु कर्मण्यतन्द्रितः मम मत्वानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः न कुर्याः कर्म चेदहं शङ्करस्य च कर्ता स्याम् वहन्यामि मा प्रजाः सक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांस तदा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिना जोषयेत् सर्वकर्माणा जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते गुणसम्मूढाः प्रकृतेः क्रियमाणानि
प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा तत्ताहमिति मन्यते तत्त्वमित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वानुसज्जते प्र- प्रकृते प्रकृते गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचारयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशी निर्ममो भूत्वा उद्यस्व विगतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति पाण्डवाः श्रद्धावन्तो असूयन्तः मुच्यन्ते तेऽपि कर्मभिः एत्वेतदप्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नस्तान् चेतसः सदृशं चेष्टते स्वस्यात् प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवसमागच्छेत् तौ ह्यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अदकेन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वा श्रेयः परादिव नियोजितः श्रीभगवानुवाच काम एषः क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा नित्येनं धूमेनाव्रियते मह्निः यथादर्शो न मलेन च यथोर्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि మనో इन्द्रियाणि మనోబుద్ధిः इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयज्ञे इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्यादं नियम्य भरतर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनं కాదు నాన్న ఇంద్రియ इन्द्रियाणि పరాణి इन्द्रियाणि पराणि इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः परश इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं भूत्वा संस्तभ्यात्मानमात्मना जहि शत्रुमहाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयो कर्मयोगो नाम तृतीयोऽध्यायः ఉమ్, బాగుంది. అది సెవెంత్ శ్లోకంలో యస్త్వింద్రియాణి యస్మిన్ మావి సౌండ్ వినపడింది. యస్త్వింద్రి అది చెప్పు ఒకసారి. यस्त्विन्द्रियाणि मनसा ఆ ఎక్కడ కరెక్ట్ గా చెప్పావు కానీ ఇందాక మీ సౌండ్ వచ్చింది. యస్మింద్రియాణి అది 13 శ్లోకంలో త్వఘం, అది త్వఘం అది 18 దానిలో ఏంటంటే కచ్చి కశ్చన అని వచ్చింది. నైవ తస్య కృతే నార్ధః నా కృతే నేహ కచ్చన కశ్చన ఎస్ హెచ్ సౌండ్ కూడా అక్కడ రావాలి. షా సౌండ్ చిన్న చిన్నవి. ఓకే ఈసారి మ్యామ్ బాగుంది. చాలా బాగా స్టార్ట్ చేసావు లేవు కానీ మహాప్రాణాలు చాలా వరకు ఒకటి రెండు మిస్ అయ్యాయి ఈసారి, అంతే ఎక్కువ లేవు కానీ కొన్ని మిస్ అయ్యాయి. ఈసారి అది కూడా ఇంకా కరెక్షన్ చేసుకో. ఓకేనా? ఓకే మ్యామ్ బాగుంది. ఓకేనన్నా.